ओम नमस्ते गणपते। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं दर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि। नित्यं वृत्तं वच्मि, सत्यं वच्मि। अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानवम शिष्यम्, अवपश्चातात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणार्थात्, अवचोर्धातात्, अवधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादित्योऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं तत्तष्टितते, सर्वं जगदिदं तयलयमिष्यते, सर्वं जगदिदं तय प्रत्येते। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारो स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्तं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वासुरं। गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परत्र अर्धेन्दुशीतन्तारेण रुद्धम्। एतत्तव मनुस्वरूपं। गकार पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वार शान्त्यरूपं, बिन्दुतररूपं, नादसंवारं, संहिता सन्धि शेषा, गणेशविद्या, गणिकृषिः, निचृत गायत्री छन्दः, गणपतिर्देवता। ॐ गण गणपते नमः। एकदन्ताय धीमहि, वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशधारिणं रदच्च वरदहस्ते बिभ्रान्मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजित भक्तानुकुपिन्देवं जगत्कारम् अच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात्रम् एवं ध्यायति नित्यं सविता योगिना वरः। नमः व्रातपते, नमः गणपते, नमः प्रमथपते, नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः।